इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी श्रीलंकादेशीयः राष्ट्रपतिः अनुरा कुमार दिसानायके च नवदिल्ल्यां सञ्जात द्विपक्षीय वार्तानन्तरं पारस्परिक कल्याणां प्रसंगैः सह द्विगुण कराधान राजकोषीय चौरकार्ययोः शमन प्रक्रियाणां विषये अपि चर्चां कृतवन्तौ। राज्यसभायाम् अद्य भारतीय संविधानस्य 75 वर्षाणां गौरववहा यात्रायाम् एका विशिष्टा चर्चा समारब्धा। वित्तमन्त्री निर्मला सीतारामन् इत्येषा उक्तवती यत् भारत निर्माणाय प्रतिबद्धतायाः पुनः पुष्टीकरणस्य कालः समागतः। कांग्रेस दलाध्यक्षश्च मल्लिकार्जुन खड़गे प्रशासने संविधानस्य निर्बलतायै आरोपं ख्यापितवान्। अद्य विजय दिवसस्य अवसरे 170-9 वर्षे वीरगतिं प्राप्तवतः वीरसैनिकान् प्रति कृतज्ञराष्ट्रं श्रद्धाञ्जलिम् अर्पयति। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च तबलावादकस्य जाकिर हुसैनस्य देहावसाने शोकं प्रकटितवन्तः। अपि च भारत ऑस्ट्रेलिया देशयोर्मध्ये वर्षाबाधितायां स्पर्धायां तृतीय दिवसीय क्रीडान्तं यावत् चतुर्णां क्रीडकानां हानौ भारतीयदलं 51 धावनाङ्कान् विरचितवत्। अथ वार्ताः विस्तरेण। भारत श्रीलंका देशाभ्याम् अद्य आतंकवादस्य शमनाय सहभागितापत्रेषु हस्ताक्षरं कृतम्। अपि च द्विगुण कराधान राजकोषीय चौरकार्ययोः शमन प्रक्रियाणाम् उपायेषु चर्चा जाता। उभौ देशौ श्रीलंकादेशस्य प्रशासनिक सेवकानां प्रशिक्षण क्षमता निर्माणाय एकस्य सहभागिता ज्ञापनपत्रस्य अपि आदान प्रदानं कृतवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी श्रीलंकादेशीयः राष्ट्रपतिः अनुरा कुमार दिसानायके इत्येषः च नवदिल्ल्यां सञ्जात द्विपक्षीय वार्तानन्तरं पारस्परिक कल्याणानां प्रसंगेषु चर्चां कृतवन्तौ। स्वीये वक्तव्ये प्रधानमन्त्री नरेन्द्र मोदी प्रसन्नतां प्रकटयन् उक्तवान् यत् श्री दिसानायके इत्येषः राष्ट्रपतित्वेन स्वीय विदेशयात्रायै भारतं प्रत्यागतवान् इति। हमें खुशी है कि राष्ट्रपति के रूप में अपनी पहली विदेश यात्रा के लिए आपने भारत चुना है। आज की इस यात्रा से हमारे संबंधों में नई गति और ऊर्जा का सृजन हो रहा है। हमने अपनी पार्टनरशिप के लिए एक फ्यूचरिस्टिक विजन अपनाया है। हमने अपनी आर्थिक साझेदारी में इन्वेस्टमेंट लेड ग्रोथ और कनेक्टिविटी पर बल दिया है। असौ अग्रे कथितवान् यत् यात्रेयं द्वयोः देशयोः सम्बन्धेषु नवीनां ऊर्जां गतिं च जनयति इति। श्रीमोदिना अभिव्यक्तं यत् साम्प्रतं यावत् भारतेन श्रीलंकादेशाय $5 मितस्य ऋणानुदानस्य साहाय्यं प्रदत्तम्। अग्रे च भारत श्रीलंकयोः जनानां मध्ये निहितः सम्बन्धः सभ्यताभिः सह संयुक्तोऽस्तीति। श्रीमोदी न्यगादीत् यत् पालीभाषायाः शास्त्रीय भाषात्वेन अभिज्ञाने श्रीलंकायामपि जनैः प्रसन्नता अभिव्यक्ता इति। पीपल टू पीपल संबंध हमारी सभ्यताओं से जुड़े हैं। जब भारत में पाली भाषा को क्लासिकल भाषा का दर्जा दिया गया तो श्रीलंका में भी उसकी खुशी मनाई गई। अद्य प्रातःकाले राष्ट्रपति भवनस्य परिसरे अतिथिगणमान्यस्य श्री दिसानायके इत्येतस्य औपचारिकं स्वागतं समभवत्। तदनु श्री दिसानायके इत्येषः राजघाटं प्रति गत्वा श्रीमते महात्मा गान्धिने पुष्पाञ्जलिं समर्पितवान्। अवधेयास्पदं वर्तते यत् भारतस्य त्रिदिवसीय यात्रायां समागतः एषः राष्ट्रपतिः रविवासरे नवदिल्लीं सम्प्राप्तवान्। राज्यसभायाम् अद्य भारतस्य संविधानस्य 75 वर्षाणां गौरववहा यात्रायाम् एका विशिष्टा चर्चा समारब्धा। अस्यां चर्चायाम् अभिव्यक्तेः स्वतन्त्रतायाः, संविधानस्य च रक्षायाः विषये विपक्षदलाय प्रत्युत्तरं प्रदातुं शासनारूढपक्षतः वित्तमन्त्री निर्मला सीतारामन् इत्येषा उपस्थितवती। अत्रावसरे असौ उक्तवती यत् भारत निर्माणाय प्रतिबद्धतायाः पुनः पुष्टीकरणाय कालः समागतः। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गेः प्रशासने संविधानस्य निर्बलतायाः कृते आरोपं ख्यापितवान्।
संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी, रक्षामन्त्री राजनाथ सिंहः च अद्य विजयदिवसस्य अवसरे 1,70,910 वर्षे वीरगतिं प्राप्तवतः हुतात्मनः वीरसैनिकान् प्रति श्रद्धाञ्जलिम् अर्पितवन्तः। एकस्मिन् सामाजिक सन्देशपटले राष्ट्रपतिः मुर्मुः वीरान् संस्मरन्ती उक्तवती यत् तेषां वीराणां कथाः प्रत्येकं भारतीयं प्रेरयन्ति, राष्ट्रिय गौरवस्य स्रोतत्वेन एव तिष्ठन्ति च। उपराष्ट्रपतिः जगदीप धनखडः अपि हुतिङ्गतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिम् अददात्। सः सैनिकानां वीरतायाः, निःस्वार्थ त्यागस्य च प्रशंसाम् अकरोत्। सामाजिकान्तर्जालपटले प्रधानमन्त्रिणा नरेन्द्र मोदिना वीरसैनिकानां साहसस्य, त्यागस्य च सम्मानं कृत्वा सैनिकानां निःस्वार्थ समर्पणं, दृढसङ्कल्पः च राष्ट्रस्य रक्षणं, वैभवं च आनयताम् इति उक्तः। सैनिकानां त्यागः सर्वदा भाविवंशं प्रेरयिष्यति तथा च राष्ट्रस्य इतिहासे गभीरतया सन्निहितो भविष्यति इत्यपि श्रीमोदी उक्तवान्। एनं दिवसं संस्मरन् रक्षामन्त्री राजनाथ सिंहः अपि नवदिल्ल्याः राष्ट्रिययुद्धस्मारके पुष्पमालाम् अर्पितवान्। रक्षासचिवः सञ्जय सेठः, रक्षासचिवः जनरल अनिल चौहानः, सेनाध्यक्षः जनरल उपेन्द्र द्विवेदी, वायुसेनायाः प्रमुख एयर चीफ मार्शल इत्येषः AP सिंहः इत्येते पुष्पमालाम् अर्पणं कुर्वन्तः हुतात्मभ्यः श्रद्धाञ्जलिं प्रदत्तवन्तः। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च तबलावादकस्य जाकिर हुसैनस्य देहावसाने शोकं प्रकटितवन्तः। राष्ट्रपतिः द्रौपदी मुर्मुः सामाजिक सञ्जालीयपटले प्रोक्तवती यत् श्री जाकिर हुसैनः स्व अद्वितीय सृजनशीलतायाः, आविष्कारशीलतायाः च कृते प्रसिद्धः आसीत्। भारत पश्चिमदेशयोः मध्ये सङ्गीतपरम्पराणां मध्ये सेतुसदृशः सः आसीत्। तस्य मृत्युः सङ्गीतजगते महती हानिः इति अवदत्। उपराष्ट्रपतिः जगदीप धनखडः अकथयत् यत् भारतीय शास्त्रीय सङ्गीतं वैश्विक मञ्चं प्रति नेतुम् एकः प्रसिद्धः तबलावादकः जाकिर हुसैनः भारतस्य सांस्कृतिक परिदृश्ये समृद्धं न्यासं नीतवान्। सामाजिक सन्देशपटले प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् जाकिर हुसैनः भारतीय शास्त्रीय संगीतस्य जगति क्रान्तिम् आनीतवान्। प्रधानमन्त्रिणा इत्यपि उक्तं यत् सः तबलावाद्ययन्त्रं वैश्विकमञ्चे आनयत, स्वस्य अप्रतिमतालेन कोटिशः जनान् आकृष्टवान्, अपि च तस्य प्रतिष्ठितप्रदर्शनानि, आत्मानुभूतियुतानि साङ्गीतिकसंरचनानि च सङ्गीतकाराणां, सङ्गीतप्रेमिणां च कृते प्रेरणां दास्यन्ति। केन्द्रप्रशासनेन अद्योक्तं यत् अस्मिन् वित्तवर्षावधौ प्रायशः श्रमविवादेन सह वृत्त्या सह सम्बद्धानि 12,000 प्रकरणानि समाधानाख्ये पटले पञ्जीकृतानि। लोकसभायाम् एकस्य प्रश्नस्य उत्तरे श्रमवित्तमन्त्रिणा मनसुख माण्डविया इत्यनेन उक्तं यत् एतेषु 7,000 प्रकरणानां समाधानानि सन्ति विहितानि। केन्द्रीय मन्त्रिणा एतदपि उक्तं यत् आनुतोषिक देय अधिनियम अथ श्रमदेय अधिनियमान्तर्गतञ्च 21,000 प्रकरणानि पञ्जीकृतानि आसन्। अधिकारिभिश्च पादोन-9,000 प्रकरणानां समाधानं विहितमस्ति। अथ च क्रीडावार्तायाम् भारत ऑस्ट्रेलिया देशयोर्मध्ये प्रचल्यमानायां बॉर्डर गावस्कर क्रिकेट निकषस्पर्धा मालिकायां तिसृषु स्पर्धासु वर्षाबाधितायां तृतीयायां स्पर्धायां दिवस क्रीडान्तं यावत् चतुर्णां क्रीडकानां हानौ भारतीयदलं 51 धावनाङ्कान् विरच्य क्रीडति। स्पर्धेयं ऑस्ट्रेलिया देशस्य ब्रिस्बेन नगरस्य गाबा क्रीडाङ्गणे क्रीड्यते। इति वार्ताः।